वाल्मीकीय रामायणं वालकाण्डं अथ एकत्रिंशः सर्गः अथ ताम्रजनीं तत्र कृतार्थौ रामलक्ष्मणौ उषतुर्मुदितौ वीरो प्रहिष्टेनान्तरात्मना प्रभातायां तु सर्वायां कृतप्रौढमानिकक्रियौ विश्वामित्रमृषिश्चान्यान् सहिताभिजग्मतुः अभिवाद्य मुनिश्रेष्ठं ज्वलन्तमिव पावकम् उचुतुः परमोदारं वाक्यं मधुरभाषिणौ इमौ स्म मुनिसार्दूल किङ्करौ समुपागतौ आज्ञापय मुनिश्रेष्ठ शासनं करवावकिम् एवमुक्ते तयोर्वाक्ये सर्व एव महर्षयः विश्वामित्रं पुरस्कृत्य रामं वचनमब्रुवन् मैथिलस्य नरश्रेष्ठ जनकस्य भविष्यति यज्ञः परमधर्मिष्ठस् तत्र यस्यामहे वयं त्वं चैव नरसार्दूल सहास्माभिर्गमिष्यसि अद्भुतं च धनुरत्नं तत्र त्वं द्रष्टुमर्हसि तद्धि पूर्वं नरश्रेष्ठ दत्तं सदसि दैवतेः अप्रमेयवलं घोरं मखे परमभास्वरं नास्य देवा न गंधर्वा नासुरा न च राक्षसः कर्तुमारोपणं सक्ता न कथं च न मानुषः धनुषस्तस्य वीर्यं हि जिज्ञासन्तो महीक्षितः न सेकूरारोपयितुं राजपुत्रा महाबलः तद्धनुर्नरसार्दूल मैथिलस्य महात्मनः तत्र द्रक्ष्यसि काकुत्स्थ यज्ञं च परमाद्भुतं तद्वि यज्ञफलं तेन मैथिलेनोत्तमं धनुः याचितं नरसार्दूल शुनाभं सर्वदेवतेः आयागभूतं नृपतेस्तस्य वेश्मनि राघव अर्चितं विविधैर्गन्धैर्धूपैश्चा गुरुगन्धिभिः एवमुक्त्वा मुनिवरः प्रस्थानमकरोत्तदा सरसिसङ्गः सकाकुत्स्थ आमन्त्र्य वनदेवतः स्वस्ति वस्तु गमिष्यामि सिद्ध सिद्धाश्रमादहम् उत्तरे जाह्नवीतीरे हिमवन्तं शिलोच्चयम् इत्युक्त्वा मुनिसार्दूलः कौशिकः स तपोधनः उत्तरां दिशमुद्दिश्य प्रस्थातुमुपचक्रमे त्वं व्रजन्तं मुनिवर मन्वगादानुसारिणं सकटिशतमात्रं तु प्रयाणे ब्रह्मवादिनां मृगप्रक्षेगणाश्चैव सिद्धाश्रमनिवासिनः अनुजग्मुर्महात्मानं विश्वामित्रं तपोधनं ते गत्वा दूरमध्वानं लम्बमाने दिवाकरे वासं चक्रुर्मुनिगणः शोणाकुले समाहितः तेस्तं गते दिनकरे स्नात्वा हुतहुतासनः विश्वामित्रं पुरस्कृत्य निसे दूरमितोजसः रामोऽपि सह सौमित्रिर्मुनिस्तानाभिपूज्य च अग्रतो निससादाथ विश्वामित्रस्य धीमतः अथ रामो महातेजा विश्वामित्रं तपोधनं प्रप्रच्छ मुनिसार्दूलं कौतूहलसमन्वितं भगवान् कोऽन्वयं देशः समृद्धवनशोभितः श्रोतुमिच्छामि भद्रं ते वक्तुर्मर्हसि तत्त्वतः नोदितो रामवाक्येन कथयामास सुब्रतः तस्य देशस्य निखिल मृषिमध्ये महातपः इत्यर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वालकाण्डे एकत्रिंशः सर्गः।